श्रीनागकवचं प्रारम्भम्। नागराजस्य देवस्य कवचं सर्वकामदं ऋषिरस्य महादेवो गायत्री छन्दईरितः। ताराबीजं शिवाशक्तिः क्रोधबीजस्तु कीलका। देवता नागराजस्तु फनामपि विराजितः। सर्वकामार्थसिद्ध्यर्थे विनियोगः प्रकीर्तितः। अनन्तो मे शिरः पातु कण्ठं सङ्कर्षणस्तदा। कर्कोटको नेत्रयुग्नं कपिलः कर्मयुग्मकं। वक्षस्थलं नागयक्षः बाहुकालभुजङ्गमम्। उदरं धृतराष्ट्रस्य वज्रनागस्तु पृष्ठकं। मर्माङ्गमश्वसेनस्तु पादावस्वतरोवतु। वासुकिः पातु मां प्राच्ये आग्नेयान्तु धनुञ्जयः। तक्षको दक्षिणे पातु नैऋत्यां शङ्खपालकः। महापद्मः प्रतीच्यां तु वायव्यां शङ्खनीलकः। उत्तरे कम्बलः पातु ईशान्यां नागभैरवः। ऊर्ध्वं चैरावतोदस्तात् नागबेतालनायकः। सदा सर्वत्र मां पातु नागलोकाधिनायकः। इति नागकवचं सम्पूर्णम्।